इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। मई मासस्य 7 दिनाङ्कस्य तृतीयचरणस्य लोकसभा निर्वाचनात् पूर्वं देशे निर्वाचनप्रचारः चरमसीमायां वर्तते। प्रधानमन्त्रिणा अथ भाजपा दलस्य वरिष्ठनेत्रा श्री नरेन्द्र मोदिना उक्तं यत् दशकोटिभ्यः अधिकाः महिला स्वसहायता समूहाः आर्थिक सहायतायाः लाभं प्राप्तवन्तः। इथेनालस्य इन्धनेन सह मिश्रणेन कृषकैः 70,000 कोटिरूप्यकाणि समार्जितानि। भारतीय निर्वाचन आयोगेन बहिर्मणिपुर संसदीय क्षेत्रस्य 6 मतदान क्षेत्रे केन्द्रेषु एप्रिल 30 दिनाङ्के प्रातः 7 वादनतः सायं 4 वादनपर्यन्तं पुनः मतदानं कर्तुं निर्देशः प्रदत्तः। 3 भारतीय क्रीडकाः धीरज बोम्मादेवरः, तरुण दीपरायः, प्रवीण जाधवश्च शांघाई नगरे पुरुष धनुर्बाण विश्वचषक स्पर्धायां स्वर्णपदकं विजितवन्तः। अपि च IPL क्रिकेट प्रतिस्पर्धा मालिकायाम् अद्य अहमदाबाद नगरे नरेन्द्र मोदी क्रीडाङ्गणे गुजरात टाइटन्स अथ रॉयल चैलेंजर्स बेंगलुरु दलयोर्मध्ये स्पर्धा प्रचलति। अथ वार्ताः विस्तरेण। मई मासस्य 7 दिनाङ्कस्य तृतीयचरणस्य लोकसभा निर्वाचनात् पूर्वं देशे निर्वाचनप्रचारः चरमसीमायां वर्तते, यत्र प्रमुख राजनैतिक दलानां शीर्षनेतारः देशे सर्वत्र सभाभिः शोभायात्राभिश्च मतदातॄन् आकर्षयितुम् आरम्भं कृतवन्तः। 10 राज्येषु तथा 2 केन्द्रशासितप्रदेशयोः 95 संसदीय आसनानां कृते मई मासस्य 7 दिनाङ्के मतदानं भविष्यति। अस्मिन् चरणे 51,300+ अभ्यर्थिनः स्वभाग्यं परिशीलयन्ति। भाजपा दलस्य वरिष्ठनेत्रा अथ प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना अद्य कर्नाटकस्य बेलगावी नगरे, शिरसी नगरे, दावणगेरे नगरे च बृहत् जनसभाः सम्बोधिताः। जनसभायां वदन् प्रधानमन्त्री श्री नरेन्द्र मोदी सूचितवान् यत् विगत 10 वर्षेषु तस्य सर्वकारेण कृषक उत्पादक संघटनस्य माध्यमेन लघुकृषकाणां सहायता कृता, येन निवेश व्ययस्य न्यूनता साधिता तथा सर्वकारेण कृषि उत्पादनां विक्रयणार्थं विपण्यश्च समुद्घाटिताः। 10 कोटिभ्यः अधिकाः महिला स्वसहायता समूहाः आर्थिक सहायतायाः लाभं प्राप्तवन्तः। इथेनालस्य इन्धनेन सह मिश्रणेन कृषकैः 70,000 कोटिरूप्यकाणि समार्जितानि। तेनोक्तं यत् तस्य सर्वकारेण पारिता भारतीय न्याय संहिता विधिव्यवस्थायाः उत्तम प्रबन्धनं सुनिश्चितं करिष्यति। तेन आरोपितं यत् कर्नाटकस्य कांग्रेस सर्वकारेण पूर्व भाजपा सर्वकारेण प्रधानमंत्री कृषि सम्मान योजनायाः माध्यमेन कृषकाणां कृते दत्तानां 4,000 रूप्यकाणां स्थगनं कृतमस्ति। कर्नाटक राज्ये कांग्रेस पक्षस्य मतकोषस्य तुष्टीकरण राजनीत्याः च कारणेन कर्नाटके विधिविधान व्यवस्था क्षीणतां गच्छति इति सः आरोपितवान्। तेन हुब्बಳ್ಳಿ नगरे नेहा हिरेमठस्य हत्यायाः, रामेश्वरं कैफे इत्यत्र बम्ब विस्फोटस्य विषये अपि उक्तम्। कासगंज मंडले भाजपा दलस्य वरिष्ठ नेत्रा एवं गृहमन्त्रिणा अमित शाह महोदयेन राजनैतिक सभायाः सम्बोधनं कृतम्। अस्मिन् अवसरे श्री शाहः अयोध्यायां प्राणप्रतिष्ठा समारोहे भागग्रहणं न कृतम् इति विपक्षस्य उपरि वाक्प्रहारं कृतवान्। अथ सः अवोचत् यत् घोषणापत्रे कृताः सर्वाः प्रतिज्ञाः भाजपा दलेन पूर्णीकृताः। बरेली मंडलस्य बदायून एवं आओनला क्षेत्रयोः भाजपा दलस्य वरिष्ठ नेता एवं उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः जनसभाः संबोधितवान्। सः पश्चात् एटा मंडले एकां सभां संबोधयिष्यति। संभल मंडले समाजवादी दल प्रत्याशी दल प्रमुखः अखिलेश यादवः प्रचारं कृतवान्। सः भाजपा दलस्य उपरि बहुधा आरोपयन् अवदत् यत् निर्वाचनस्य प्रथमचरणद्वये उत्तरप्रदेशस्य जनाः दलाय उपयुक्तम् उत्तरं दत्तवन्तः, अथ तस्य गठबन्धनं जनसमूहस्य प्रचण्डं समर्थनं च प्राप्नोति। श्री अखिलेश यादवः बरेली मंडले अपरां राजनैतिक सभां संबोधयिष्यति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय निर्वाचन आयोगेन बहिर्मणिपुर संसदीय क्षेत्रस्य 6 मतदान केन्द्रेषु एप्रिल मासस्य 30 दिनाङ्के प्रातः 7:00 सायं 4:00 पर्यन्तं पुनः मतदानं कर्तुं निर्देशः प्रदत्तः। भारतीय निर्वाचन आयोगेन लोकसभा निर्वाचनस्य द्वितीय चरणान्तर्गतम् एप्रिल मासस्य 26 दिनाङ्के एतेषु 6 मतदान केन्द्रेषु कृतं मतदानं शून्यमिति घोषितम्। दिल्ली कांग्रेस दलस्य अध्यक्षः अरविंद सिंह लवली स्वपदात् त्यागपत्रं दत्तवान्। कांग्रेस अध्यक्षाय मल्लिकार्जुन खड़गे इत्यस्मै लिखिते पत्रे लवली महोदयः अवदत् यत् दिल्ली कांग्रेस एककम् आम आदमी दलेन सह गठबन्धनस्य विरुद्धमस्ति। यद्दलं केवलं कांग्रेस दलस्य विरुद्धं मिथ्या दुष्ट भ्रष्टाचार आरोपान् स्थापयित्वा एव निर्मितम् अस्ति, तथापि कांग्रेस दलेन दिल्ली नगरे आम आदमी पार्टी दलेन सह मित्रतां कर्तुं निर्णयः कृतः। श्री लवली अवदत् यत् दिल्ली कांग्रेस दलस्य दलकार्यकर्तारः आप दलस्य मिथ्या प्रचारेण असन्तुष्टाः सन्ति। सः अवदत् यत् दिल्ली नगरे आम आदमी दलस्य शासनकाले दिल्ली नगरस्य पूर्व मुख्यमन्त्रिणः शीला दीक्षितस्य सर्वकारे कृतस्य विकासकार्यस्य तुलनायां सार्वजनिक मूलसंरचना भृशं दुर्गतां गता। भारतीय ऋतुविज्ञान विभागेन पश्चिमबंगे गंगातटीय ओडिशायां च तीव्र उष्णतायाः स्थितेः रक्तवार्णिकी सञ्चेतना प्रसारिता। बिहारे, झारखंडे, रायलसीमायां, कर्नाटके, तमिलनाडुराज्ये, केरले, माहे इत्यत्र, कोंकणे, उत्तरप्रदेशे, तटीय आन्ध्रप्रदेशे, यानम् इत्यादिषु पृथक् पृथक् क्षेत्रेषु उष्णतायाः स्थितिः आगामिषु 4-5 दिनानि यावत् भवितुं शक्नोति। IMD इति भारतीय ऋतुविज्ञान विभागेन उक्तं यत् श्वः यावत् पश्चिमास्सां, मेघालय, त्रिपुरा राज्येषु उष्ण आर्द्रस्थितेः अत्यन्तं संभावना विद्यते। केरल, माहे, तटीय कर्नाटक, तटीय आन्ध्रप्रदेश, यानं कोंकण क्षेत्रेषु च मई मासस्य 1 दिनाङ्कं यावत् एतादृशी उष्णतायाः स्थितिः भवितुं शक्नोति। तत्रैव ऋतुविभागेन श्वः हिमाचलप्रदेशे, उत्तराखण्डे, जम्मूकश्मीरे, गिल्गिट् बल्टिस्ताने, मुजफ्फराबादे च वृष्टेः, हिमपातस्य च पूर्वानुमानं कृतमस्ति। पूर्वोत्तरभारते आगामि 2-3 दिनानि यावत् वज्रपातस्य, विद्युद्योतनस्य च पूर्वानुमानं कृतमस्ति। अद्य दिल्ल्याम् आकाशः आंशिकरूपेण मेघाच्छादितः भविष्यति। अधिकात् न्यूनं पर्यन्तं तापमानं 29-22 डिग्री सेल्सियस् पर्यन्तं भवितुं शक्नोति। खानन मन्त्रालयः श्वः नवदिल्ल्यां लाभप्रदतां प्रसंस्करणक्षमतां च संवर्धनाय विशिष्ट खनिज शिखर सम्मेलनस्य आयोजनं करिष्यति। द्विदिवसीयात्मकमिदं शिखर सम्मेलनं विशिष्ट खनिजानां लाभस्य प्रसंस्करणस्य च क्षेत्रे सहयोगं संवर्धनाय, ज्ञानस्य आदानप्रदानाय, नवाचारं च संवर्धनाय विनिर्मितः एकः महत्वपूर्णः कार्यक्रमः अस्ति। मन्त्रालयेन उक्तं यत् इदं शिखर सम्मेलनं भारतस्य तीव्र आर्थिक वृद्धेः महत्वाकांक्षिणः स्वच्छ ऊर्जा लक्ष्यस्य च पृष्ठभूम्याधारितं भविष्यति। शिखर सम्मेलने शीर्षोद्योगिनः, स्टार्टअप संस्थाः, सर्वकारस्य अधिकारिणः, वैज्ञानिकाः, शिक्षाविदः, नीतिविशेषज्ञाः च समाविष्टाः भविष्यन्ति। भारतीय दलेन शांघाई नगरे अद्यावधि धनुर्बाण विश्वचषक स्पर्धायां 5 स्वर्णपदकैः, 2 रजतपदकाभ्याम्, 1 कांस्यपदकेन सह 8 पदकानि प्राप्तानि। धीरज बोम्मादेवरः, तरुण दीपरायः, प्रवीण जाधवः च इति 3 भारतीय क्रीडकाः पुरुषदलस्पर्धायां दक्षिणकोरियायाः ओलिम्पिक विजेतॄन् पराजय्य 5मं स्वर्णपदकं प्राप्तवन्तः। एतेन भारतस्य आगामि पेरिस् ओलिम्पिक क्रीडायां प्रवेशस्य संभावना वर्धिता। IPL क्रिकेट क्रीडा प्रतिमालिका स्पर्धायाम् अद्य अहमदाबादस्थ नरेंद्र मोदी क्रीडाङ्गणे गुजरात टाइटन्स अथ रॉयल चैलेंजर्स बेंगलुरु दलयोर्मध्ये स्पर्धा प्रचलति इति वार्ताः।